तर्हि परह्यः किं कृतम् अस्माभिः? भवद्भिः चिन्तितं खलु परह्यः पाठः यः पठितः अस्माभिः? अहम् एकवारं स्मारयामि, तत्र एवं जातम्, अप्रामाण्यज्ञानं कारणतायाः विघटकं भवति. नाम यत्र अप्रामाण्यज्ञानं जातं ततः परं धूमलिङ्गकपरामर्शः पर्वतावन्निव्याप्य धूमवान् इत्याकारकः, ततः परं पर्वतावन्निव्याप्य आलोकवान् इत्याकारकः, तत्र अप्रामाण्य वस्तुगत्या परामर्शः अग्रिमक्षणे स्वीयं कार्यं जनयति. परामर्शः फलोपदायको भवति. फलोपदायको भवति इत्युक्तौ भवन्तः स्मरन्ति, अस्माभिः तर्कसङ्ग्रहतः एव फलोपदायकत्वं पठ्यते. कारणत्वं तत्र करणत्वं फलोपदायकत्वम् एकम्, एवं व्यापारवदसाधार असाधारणकारणत्वम् इत्यपि एकम्. परामर्शस्तु फलोपदायको भवति, नाम स्वाव्य स्वोत्पत्ते अग्रिमक्षणे कार्यं जनयति. किन्तु प्रथमक्षणे अप्रामाण्यज्ञानमस्ति, द्वितीयक्षणे परामर्शः उत्पन्नः, तर्हि परामर्शः उत्पत्त्यक्षणे अप्रामाण्यज्ञान आस्कन्दितः अस्ति, प्रामाण्यज्ञानविशिष्टः अस्ति, अतः सः अग्रिमक्षणे कार्यं न जनयति. तस्मिन् क्षणे आलोकलिङ्गकपरामर्शः जायते. आलोकलिङ्गकपरामर्शः यदा जायते तत्क्षणे अप्रामाण्यज्ञानं नश्यति, तदा अग्रिमक्षणे पर्वता उभाभ्यां परामर्शाभ्यां मिलित्वा स्वीयं कार्यं जायते, पर्वतो विन्यमान इत्याकारिक अनुमितिर्जायते. इदानीम् अस्मिन् स्थले अस्माकं क्लेशो नास्ति. इदानीम् अत्र तु मया एकत्र समन्वयः प्रदर्शितः तद्दिने. अद्य ईषद्विलक्षणं स्थलं पश्यामः. सैव परिस्थितिरस्ति, यत्र पर्वतः यत्र प्रथमक्षणे अप्रामाण्यज्ञानं भाविज्ञानम् अप्रमा इत्याकारकं, द्वितीयक्षणे धूमलिङ्गकः पर्वतपक्षकः परामर्शः, पर्वतः वह्निव्याप्य धूमवान् इत्याकारकः, तृतीयक्षणे आलोकलिङ्गकपरामर्शः स च द्रव्यपक्षकः महानसपक्षकः, नाम द्रव्यपक्षक इत्येव सम्यक् अस्ति. तर्हि नाम पर्वतः वह्निव्याप्य पर्वत द्रव्यं वह्निव्याप्य आलोकवत् इत्याकारकः परामर्शः, ततः परम् अनुमितिः. मया पूर्वमेव स्थलं दर्शितं, तत्र तु एकैव पक्षः, पर्वते पक्षः उभयत्र विशेषविधया भासते, अतः जायमाना अनुमितिः पर्वतो अन्यमान् इत्येव,
तस्यामन्वितौ आलोकलिंगक परामर्शजन्यत्वं धूमलिंगक परामर्शजन्यत्वं अस्ति विषया समानया अस्ति इति कृत्वा पर्वतो अन्यमान इत्येव अनुमिति। अत्र तु कथम् अस्ति, पर्वतः अतः तु कार्यद्वयं भवेत्। कार्यद्वयम् इत्यपेक्षया पर्वतः वह्निमान इत्यनुमितिरपि अग्रिमक्षणे इष्टा, द्रव्यं वह्निमत इत्याकारिक अनुमितिरपि अग्रिमक्षणे इष्टा, तर्हि समूहालम्बनात्मिक अनुमितिर्भवेत्। पर्वतः वह्निमान, द्रव्यं वह्निमत् इत्याकारिक उभयोरपि विषययोः नाम वह्निमत् पर्वतस्य वह्निमत् द्रव्यस्य च उपस्थापक सामग्री पूर्वक्षणे अस्ति, उभयविध परामर्श अस्ति, अप्रामाण्य ज्ञान अनास्कंदितः, अतः तत्र समूहालम्बनात्मक अनुमितिर्भवेत्। इदं गृहीतं सर्वैः। हेलो। एकवारं फलद्वयम् एकवारं कथयतु। तत् फलद्वयम् अहम् इति वाक्यम् पक्षे एव भेदः वर्तते, एकत्र पर्वतः पक्षः, एकत्र द्रव्यं पक्षः। तर्हि प्रथमक्षणे अप्रामाण्यज्ञानम्, अप्रामाण्यज्ञानस्य आकारः भाविज्ञानम् अप्रमा। द्विविधम् अप्रामाण्यज्ञानं भवति, पूर्वोत्पन्नं ज्ञानम् अप्रमा इत्येकं, भाविज्ञानम् अप्रमा इति द्वितीयं। प्रकृते तु भाविज्ञानम् अप्रमा इत्याकारकम् अप्रामाण्यज्ञानम्। अग्रिमक्षणे पर्वतः वह्निव्याप्य धूमवान् इत्याकारकः प्रसिद्धः परामर्शः। तृतीयक्षणे पर्वतः पर्वतमास्तु, द्रव्यं वह्निव्याप्य आलोकवत् इति परामर्शः। गृहीतम्? आम् द्वौ परामर्शौ आम् ततः परं चतुर्थे क्षणे अनुमितिः, पर्वतः वह्निमान्, द्रव्यं वह्निमत् इत्याकारिका अनुमितिः। जायत न वा? सौरव द्वयोरपि मुखं चलितं दृश्यते, अन्येषां स्पन्दनं नास्ति। सर्वा प्रथमः तु जायते आलोकवान् पर्वतः द्रव्यम् आलोकवत् तत्र वयं जायते, सामग्री वर्तते चेत् कार्यम् अवश्यं भवति। आम् तर्हि उभय सामग्री समवधाने, सामग्री यदा भवति तदा प्रतिबन्धः यदि केनचित् न क्रियते तर्हि कार्यम् अवश्यं जायते इति भवता सर्वत्र द्रष्टव्यं। कार्योत्पादिका सामग्री, प्रतिबन्धकस्य च अभावः, एतद् उभयं भवति चेत् कार्यम् अवश्यं जायते। तस्मात् पर्वतो वह्निमानित्यनुमितिः, द्रव्यं वह्निमत इत्यपि अनुमितिः जायते, किन्तु कार्यद्वयं भिन्नं भिन्नं न भवति, एकस्मिन्नेव क्षणे ज्ञानद्वयं नोत्पद्यते। भवन्तः इदं जानन्ति खलु? आम् का नियमात्र उच्यते अस्माभिः? अत्र आत्मनः ये विशेषगुणाः ते युगपत् नोत्पद्यन्ते। एकस्मिन्नेव क्षणे ज्ञानं, तस्मिन्नेव क्षणे इच्छा, उभयोर उत्पत्ति नास्ति, उत्पत्तिर्न भवति। एकस्मिन् क्षणे समवधानं भवति, यथा
पूर्वक्षणे अप्रामाण्य ज्ञानं जातं तदेकं ज्ञानं, द्वितीयक्षणे एकं ज्ञानं जातं तद्वितीयं ज्ञानं, द्वितीयक्षणे ज्ञानद्वयमपि सहैव भवतः, ज्ञानद्वयं सहैव भवति किन्तु उत्पत्तिः सह न भवति। अतः परोत्वन्निमान् इत्येकानुमितिः, पुनः द्रव्यं वन्निमत् इति एकानुमितिः, अनुमितिद्वयम् एकस्मिन् क्षणे न भवति। किन्तु इदं तु सम्भवति, जायमाना एका अनुमितिः सा या भवता यावत् पदा विषया तत्र वर्धयितुम् इष्यन्ते तावद् विषयिणी अनुमितिर्भवितुम् अर्हति। नाम पर्वतवन्निमा वन्निव्याप्यधूमवान् इति परामर्शेण यादृशविशिष्टपदार्थः बोध्यते तद्विषयिणी, द्रव्यं वन्निव्याप्य आलोकवत् इत्याकारकपरामर्शेण यादृशविशिष्टपदार्थः बोधयितुं शक्यते तादृशपदार्थविषयिणी सा अनुमितिर्भवेत्। अतः समूहालम्बनात्मक अनुमितिरङ्गीक्रियते तत्र। गृहीतम्? तर्हि इदानीम् अस्माकम् अत्र व्यभिचारः प्रदर्शनीयो भवति। कथं व्यभिचारः? मया तद्दिने उक्तमासीत् परामर्शानुमित्योः द्वयोरपि धर्मितावच्छेदकतासम्बन्धेन कार्यकारणभावः भवति। तर्हि तत्र वन्निव्याप्यधूमवान् पर्वत इत्याकारकयः परामर्शः स धर्मितावच्छेदकतासम्बन्धेन पर्वते वर्तते, पर्वतत्वे वर्तते, तत्र पर्वतोन्निमान् इत्याकारिक अनुमितिः धर्मितावच्छेदकतासम्बन्धेन जायते। अत्र परामर्शद्वयम् अनुमितेः प्राक्षणे अस्ति, तर्हि ताभ्यां तु एकैव अनुमितिर्जायते। तर्हि इदानीं वन्निव्याप्यधूमवान् पर्वतः इति इयं या अनुमितिः सा पर्वतः वन्निव्याप्यधूमवान् इत्याकारकपरामर्शस्यापि कार्यम्। वन्निव्याप्य आलोकवद्द्रव्यम् इत्याकारकपरामर्शस्यापि कार्यम्, उभयोरपि कार्यं खलु। तर्हि वन्निव्याप्य आलोकवान् पर्वतः वन्निव्याप्य धूमवान् इत्याकारकपरामर्शः धर्मितावच्छेदकतासम्बन्धेन पर्वतत्वे वर्तते, तत्र पर्वतत्वे इयम् अनुमितिः धर्मितावच्छेदकतासम्बन्धेन जायते। एवमेव वन्निव्याप्य आलोकवत् द्रव्यम् इत्याकारकः परामर्शः धर्मितावच्छेदकतासम्बन्धेन द्रव्यत्वे वर्तते, तत्र इयम् अनुमितिः धर्मितावच्छेदकतासम्बन्धेन द्रव्यत्वे जायते। नाम वन्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रकारता निरूपित द्रव्य विशेषतावच्छेदकतासम्बन्धेन अनुमिति द्रव्यत्वे जायते। किन्तु व्यभिचारो भवति। कथं व्यभिचारः? द्रव्यत्वे इयमनुमितिर्जायते, तत्र द्रव्यत्वे धर्मितावच्छेदकतासम्बन्धेन वह्निव्याप्य धूमवान् पर्वतः इत्याकारकः परामर्शो नास्ति। गृहीतम्? सौरव पुनः एकवारम् उच्यते, कथं वारणं कृतं? वारणं तु एतावत् नैव कृतं मया, दोषः प्रदर्श्यते, दोषः प्रदर्श्यते तत्र धर्मितावच्छेदकतासम्बन्धेन परामर्शः पक्षतावच्छेदके उत्पद्यते खलु, अनुमितिरपि पक्षतावच्छेदके धर्मितावच्छेदकतासम्बन्धेन जायते। तर्हि समूहालम्बनात्मिकाया अनुमितिः सा द्रव्यत्वेपि वर्तते पर्वतत्वेपि अस्ति, तत्र द्रव्यत्वे नाम अयं यः परामर्शः वर्तते पर्वतवन्निव्याप्य धूमवान् इत्याकारकः सः धर्मितावच्छेदकतासम्बन्धेन कुत्र वर्तते? पर्वतत्वे।
तत्र पर्वतत्वे ये मनोमिति धर्मिता अवच्छेदकता संबंधे न जायते किंतु अयम परामर्श धर्मिता अवच्छेदकता संबंधे न द्रव्यत्वे अस्ति वा नास्ति नास्ति पर्वता वन्यव्याप्य धूमवान इत्याकारक परामर्श धर्मिता अवच्छेदकता संबंधे न पर्वतत्वे अस्ति द्रव्यत्वे तु नास्ति परामर्शे तु द्रव्यत्वं न भासते द्रव्यं न भासते द्रव्यत्वेन आम पर्वतः वन्यव्याप्य धूमवान इत्येव परामर्शः अस्मिन् परामर्शे द्रव्यत्वेन द्रव्यं भासते वा धर्मविदया न भासते न भासते तर्हि अयं परामर्शः धर्मितावच्छेदकता संबंधेन द्रव्य द्रव्यत्वे अस्ति वा नास्ति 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 खलु नास्ति नास्ति किन्तु अनुमितिस्तु द्रव्यत्वे धर्मितावच्छेदकता संबंधेन अस्ति तत् कथं भवति अनुमितिः धर्मितावच्छेदकता संबंधेन द्रव्यत्वे अनुमितेः आकारः कः पर्वतः वन्यमान इति पुनः द्रव्यं वन्यमत् इत्यपि अस्ति तर्हि अत्र अनुमितिद्वयं वा एकैव अनुमितिः अनुमितिद्वयमस्ति अनुपमः किं वदति अनुमितिद्वयमस्ति अयं नित्य किं नित्यगोपाल दास नित्यगोपाल पात्र अनुमितिद्वयं सौरवस्य किं मतम् अनुमितिद्वयम् अयं ब्रह्मानन्द भवन्तः सन्ति तर्हि चतुर्णां चत्वारे खलु सन्ति चतुर्णामपि मतम् एवमेव अस्ति अनुमितिद्वयं तर्हि अनुमितिद्वयं चेत् अस्माकं क्लेशः जायते मया किञ्चित्कालपूर्वम् उक्तम् आसीत् युगपत् ज्ञानद्वयं नोत्पद्यते भवन्तः पश्यन्तु अङ्गुल्यां गणयन्तु प्रथमक्षणे अप्रामाण्यज्ञानं द्वितीयक्षणे पर्वतः वह्निव्याप्य धूमवान् इत्याकारकः परामर्शः गण्यते आम् तृतीयक्षणे वह्निव्याप्य द्रव्यं वह्निव्याप्य आलोकवत् द्रव्यं वह्निव्याप्य आलोकवत् इत्याकारकः परामर्शः चतुर्थक्षणे अनुमितिर् भवेत् तर्हि तृतीयक्षणे परामर्शद्वयम् अस्ति न वा अस्ति खलु अस्ति तर्हि चतुर्थक्षणे द्वाभ्यां परामर्शाभ्यां स्वीयं स्वीयं कार्यं जन्यते इदम् अङ्गीक्रियते तर्हि वह्निव्याप्य आलोकवत् द्रव्यम् इत्याकारकः परामर्शः वदति अहं स्वीयं कार्यं जनयामि वह्निव्याप्य धूमवान् पर्वतः इत्याकारकः परामर्शः वदति अहं स्वीयं कार्यं जनयामि किन्तु आत्मा तु वदति मयि एकमेव कार्यं किञ्चित् भवितुम् अर्हति भवन्तः चिन्तयन्तु किं केन किं जननीयम् अहं तु ज्ञानद्वयं युगपत् न उत्पादयामि तर्हि द्वाभ्यां किं कर्तव्यम् एकस्याः अनुमितेः परम् अपरा अनुमितिः जायते अनुमितौ पुनः अनुमितिर्न जायते द्वाभ्यां मिलित्वा एकमेव ज्ञानम् उत्पादनीयं ज्ञानम् एकम् यथा वयं रेल्वे मध्ये प्रयाणं कुर्मः खलु तदेव समूहालम्बनम् इति तदेव समूहालम्बनम्
भवन्तः रेलवे याने प्रयाणं कुर्वन्ति वा? आम् कुर्वन्ति तत्र यदि वेटिङ्ग् भवति द्वयोः यदि वेटिङ्ग् भवति टि सि निकटे गम्यते भोः स्थलमपेक्षितं सः वदति आ स्थलं तु एकमेव अस्ति उभाभ्यां किं कर्तव्यम् एकस्मिन्नेव उपविश्य एकत्र उपविश्य गम्यते तत् समूहालम्बनात्मकज्ञानम् तद्वदेव अनुमितिद्वयं तु भवितुं नार्हति तस्मात् एकैव अनुमितिः उभयविषयिणी भवति वन्यवत् पर्वतविषयिणी वन्यवत् द्रव्यविषयिणी अतः अनुमितिद्वयं न एकैव अनुमितिः तस्याम् अनुमितौ द्रव्यत्वेन द्रव्यं विषयः पर्वतत्वेन पर्वतोऽपि विषयः एवं खलु आम् सर्वेषां मतं समानमस्ति वा इदानीं तर्हि अनुमितिः धर्मितावच्छेदकतासम्बन्धेन नाम वन्यत्वावच्छिन्नसंयोगसम्बन्धावच्छिन्न प्रकारतानिरूपितविशेष्यतावच्छेदकतासम्बन्धेन द्रव्यत्वे जायते जायते खलु एवम् वच्छिन्नसंयोगसम्बन्धावच्छिन्न प्रकारतानिरूपित विशेष्यतावच्छेदकतासम्बन्धेन पर्वतत्वेऽपि जायते किन्तु द्रव्यत्वे वह्निव्याप्य आलोकवद्द्रव्यम् इत्याकारकः परामर्शः अस्ति धर्मितावच्छेदकतासम्बन्धेन वह्निव्याप्य धूमवान् पर्वतः इत्याकारकः परामर्शस्तु नास्ति इदं गृहीतम् आम् आम् सर्वे ज्ञातम् आम् एवम् आम् एवं पुनः पर्वतत्वे अनुमितिर्जायते धर्मितावच्छेदकतासम्बन्धे तत्र पर्वतः वह्निव्याप्य धूमवान् इत्याकारकः परामर्शः धर्मितावच्छेदकतासम्बन्धेन अस्ति किन्तु तत्र वह्निव्याप्य आलोकवद्द्रव्यम् इत्याकारकः परामर्शः धर्मितावच्छेदकतासम्बन्धेन नास्ति इदम् तर्हि इदानीं व्यभिचारः जातः अतः किं कर्तव्यं अयं कीदृशव्यभिचारः व्यतिरेकव्यभिचारः भवेत् अतः व्यभिचारं वारयितुम् एतादृशस्थले कार्यतावच्छेदककुक्षौ कारणस्य प्रवेशः क्रियते इदं ज्ञायते भवता कार्यतावच्छेदकुक्षौ कारणस्य प्रवेशः इतः प्राक् पठितो वा अत्रैव नीलस्य घटः इत्यत्र पठितमस्ति तस्मात् प्राक् नीलस्य घटः इत्यत्र पठितमस्ति समासभ्याससाधारणं यत्र उच्यते एतेन वदन्ति न श्रूयते वा कुत्र सन्ति भवन्तः सर्वेपि न इदं स्मर्यते चेत् विषयः ज्ञायते चेत् अहम् अग्रे वदामि अन्यथा इदं विषयम् आदौ दर्शयामि उपवादयामि कथं कायतावच्छेदकुक्षौ कारणस्य प्रवेशः तस्मात् पृच्छामि वदन्तु उच्यतां पाठयन्तु भवन्तः अन्यथा दुरावृत्तिः स्यात् एकम् उदाहरणं स्वीकरोमि तर्हि एवं पश्यतु तृणारणि मणिन्यायः ज्ञायते भवता तृणेन वह्निर्जायते एवं मणिनापि वह्निर्जायते तृणारणि मणिन्यायते त्रीणि
स्थला स्वीक्रिय मैं लाघवान् रोधेन द्वयमे उच्यते तृणेन मणिना च वह्निरुत्पद्यते तर्हि जायमानं कार्यं तु उभयत्र वह्निरेव तृणेनापि वह्निरेव उत्पाद्यते मणिनापि वह्निरेव उत्पाद्यते किन्तु यत्र तृणेन वह्निर्जायते तत्र मणिर् नास्ति यत्र मणिना वन्यर उत्पाद्यते तत्र तृण यत्र मणिना वन्यर उत्पाद्यते तत्र तृणं नास्ति इति कृत्वा विविचारः ज्ञातं सर्वैः आम् आम् ज्ञातं ज्ञातम् अतः किं क्रियते तत्र कार्यतावच्छेदकोटौ कारणस्य प्रवेशः क्रियते एतादृशस्थले व्यभिचारवारणस्य द्वौ प्रकारौ स्तः एकः प्रकारः कः विजातीयवन्यं प्रति तृणं कारणं विजातीयवन्यं प्रति मणिः कारणम् इति कार्यकारणभावः कल्प्यते चेत् व्यभिचारः वाद्यते नाम विजातीयवन्यः इत्युक्तौ तृणेन यादृशवन्यर्जायते सः मणिना न जायते मणिना जायमानावन्यः अन्यादृशः तर्हि विजातीयवन्यं प्रति तृणं कारणं तं प्रति मणिः न कारणं विजातीयवन्यं प्रति मणिः कारणं तं प्रति तृणं न कारणम् इति चेत् तत्र दोषा वारयितुं शक्यते अयं प्रकारः कार्ये वैजात्यं निवेश्य विविचारवारणस्य द्वितीयः प्रकारः कार्यतावच्छेदकोटौ कारणस्य प्रवेशः कथं प्रवेशः यत्र मणिः भवति तत्र अग्रिमक्षणे वह्निर्जायते तर्हि सः वह्निः अव्यवहितोत्तरत्वसम्बन्धेन मणिविशिष्टः यत्र तृणं भवति तत्र अग्रिमक्षणे वह्निर्जायते तत्र सः वह्निः अव्यवहितोत्तरत्वसम्बन्धेन तृणविशिष्टः तर्हि तृणविशिष्टवह्निं प्रति तृणं कारणं मणिविशिष्टवन्यं प्रति मणिः कारणम् इदं गृहीतम् आम् तर्हि अत्र तृणं कारणं द्विधकार्यकारणभावः जातः इदानीं कार्यतावच्छेदकोटौ कारणं प्रविष्टम् पश्यतु भवान् किं वदति तृणविशिष्टवन्यं प्रति तृणं कारणं तर्हि तृणेन किं कार्यं जायते तृणविशिष्टं कार्यं जायते एवं खलु कार्यं तृणविशिष्टवह्निः कार्यता तृणविशिष्टवह्नौ कार्यतावच्छेदकं भवति वह्नित्वं तृणञ्च तृणविशिष्टवह्नित्वं कार्यं मणिविशिष्टवह्निः कार्यता मणिविशिष्टवह्नौ कार्यतावच्छेदकं भवति मणिविशिष्टवह्नित्वम् तर्हि कार्यतावच्छेदकुक्षौ कारणस्य प्रवेशः इदं ज्ञायते एवमेव प्रकृतेपि कार्यतावच्छेदकुक्षौ कारणस्य प्रवेशं कृत्वा दोषः वाद्यते प्रकृते अयं यः धूमलिङ्गकपरामर्शः स धर्मितावच्छेदकता सम्बन्धेन पर्वतत्वे वर्तते तर्हि वयं किं ब्रूमः वह्नित्वावच्छिन्न प्रकारतानिरूपितव्याप्तित्वावच्छिन्न प्रकारतानिरूपित धूमत्वावच्छिन्न प्रकारतानिरूपित विशेष्यतावच्छेदकता विशिष्ट विशेष्यतावच्छेदकता विशेष्यतावच्छेदकता विशिष्ट विशेष्यतावच्छेदकता सम्बन्धेन अनुमितिं प्रति तादृशपरामर्शकारणं धूमलिङ्गकपरामर्शकारणम् इति वदामि पुनर्वदामि नाम एवं पश्यतु भवन्तः पर्वतत्वे अनुमितिः अवच्छेदकतासम्बन्धेन अस्ति पर्वतत्वे परामर्शोऽपि अवच्छेदकतासम्बन्धेन अस्ति तर्हि द्वयोः सामानाधिकरण्यं
तर्हि द्वयोः अवच्छेदकतयोः समानाधिकरण्यरूपं वैशिष्ट्यं वर्तते अथवा प्रयोज्यत्वरूपं वैशिष्ट्यं वर्तते। इदं गृहीतम्? पर्वतावन्यव्याप्य धूमवान् इत्याकारक परामर्शः अवच्छेदकता सम्बन्धेन धर्मितावच्छेदकता सम्बन्धेन पर्वतत्वे उत्पद्यते। तत्रैव पर्वतोऽन्यमान् इत्याकारिक अनुमितिरपि धर्मितावच्छेदकता सम्बन्धेन उत्पद्यते। एवं खलु? आम्। तर्हि अनुमितिनिरूपितविशिष्यतावच्छेदकता परामर्श निरूपित विशेषतावच्छेदकता विशिष्टा न वा? हाँ विशिष्टा। हाँ पर्वतत्वे एव धर्मित परामर्श निरूपित विशेषतावच्छेदकता अस्ति तत्रैव अनुमिति निरूपित विशेषतावच्छेदकता अपि अस्ति। अतः अनुमिति निरूपित विशेषतावच्छेदकता पर्वत परामर्श निरूपित विशेषतावच्छेदकता विशिष्टा वैशिष्ट्यं केन सम्बन्धेन? एकं तु सामानाधिकरण्यसम्बन्धेन, द्वितीयं प्रयोज्यत्वसम्बन्धेन। तर्हि इदं गृहीतम्? आम्। सौरभेण ज्ञातम्? आम् महोदय। तर्हि वयं किं ब्रूमः? पूर्वं तु अस्माभिः किं चिन्तितमासीत्? आम्, इयम् अनुमितिः अवच्छेदकतासम्बन्धेन पर्वतत्वे जायते। तर्हि धर्मितावच्छेदकता सम्बन्धेन नाम ईषद् विवरणं कृत्वा वदामि, भवन्तः पश्यन्तु अवधानेन। पूर्वम् एवम् आसीत्, इदं ज्ञायते चेत् इदानीं यद् अस्माभिः कृतं तद् ज्ञायते। वन्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रकारतानिरूपितविशेष्यतावच्छेदकता सम्बन्धेन अनुमितिं प्रति वन्नित्वा तादृश वन्निव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता सम्बन्धेन परामर्श कारणम् इति कार्यकारणभाव पूर्वम् आसीत्। आम् आम् आसीत् आसीत्। इदानीं किं क्रियते? अस्माभिः कार्यतावच्छेदकसम्बन्धः ईषत् परिष्क्रियते। किं क्रियते अस्माभिः? वन्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता सा च पुनः कीदृशी? वन्निव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता विशिष्टा। तर्हि धूमत्वा वन्निव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता विशिष्ट वन्नित्वावच्छिन्न प्रकारता निरूपित विशिष्टतावच्छेदकता सम्बन्धेन अनुमितिं प्रति वन्निव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशिष्टतावच्छेदकता सम्बन्धेन परामर्श कारणम्। इदं ज्ञातम्? शब्दबोधो नास्ति अत्र, परामर्शानुमित्यो कार्यकारणभावः। कार्यतावच्छेदकसम्बन्धः एव भवता सम्यक् द्रष्टव्या, मया अन्यत् किमपि न क्रियते। एकवारं परामर्शः स्वीक्रियते, एकवारम् अनुमितिः स्वीक्रियते, तत्र कार्यतावच्छेदकसम्बन्धः एव परिष्क्रियते केवलम्, अन्यत् किमपि नास्ति अत्र। किमस्ति? एकवारं परामर्शः यदि उपपादनीयः तर्हि पर्वता वह्निव्याप्य धूमवान् इति एतावत्पर्यन्तं सर्वं वक्तव्यं भवति। एकैकं पदार्थं गृह्णामि तेन इदं वर्धते, बहु अतिरिक्तं किमपि नोच्यते, ते एव पदार्थाः सन्ति। शृण्वन्तु, परामर्शं गृह्णामि, पश्यतु प्रथमतः वह्निव्याप्य धूमत्वावच्छिन्न प्रकारतानिरूपित विशेष्यतावच्छेदकता आगता पुरस्तात्? तादृश अवच्छेदकता विशिष्ट
वन्यत्वावच्छिन्न इदानीम् अनुमितिर् गृहीता मया अवच्छेदकता विशिष्ट वन्यत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता आम हाँ आम सौरवेण ज्ञातम् आम आम हाँ तरही वन्यत्वावच्छिन्न वन्यव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता विशिष्ट वन्यत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन अनुमितिं प्रति वन्यव्याप्य धूमत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन परामर्श कारण वन्यव्याप्य द्वितीयं पश्यतु वन्यव्याप्य आलोकत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता विशिष्ट वन्यत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन अनुमितिं प्रति वन्यव्याप्य धूमत्वावच्छिन्न वन्यव्याप्य आलोकत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन परामर्शकार इदम् इदम् अपि इदम् गृहीतं खलु आम् किन्तु यत् द्रव्य वह्निव्याप्य आलोकवत् द्रव्यम् आलोकः अस्ति चेत् तु समाधानम् अस्ति धूमवत् द्रव्यम् इति उच्यते चेत् तु समाधानं न स्यात् न तत्रापि क्लेशो नास्ति एकत्र धर्मितावच्छेदकं द्रव्यत्वम् एकत्र धर्मितावच्छेदकं पर्वतत्वम् किन्तु वह्निव्याप्य धूमत्वावच्छिन्न प्रकारतानुरूपित विशेषतावच्छेदकता तु पर्वतत्वे अस्ति एवं पुनः द्रव्यत्वे अपि अस्ति द्रव्यत्वे नास्ति वह्निव्याप्य धूमवत् द्रव्यम् इति यदि वयं वदिष्यामः तर्हि तु अस्ति हा तदाचित् भवेत् तथा चेत् भवेत् तर्हि अस्माकं तु परामर्शः एकः धूमविषयकः अस्ति एकः आलोकविषयकः आलोकलिङ्गकः परामर्शः तदा तु समाधानम् अस्ति किन्तु तथैव उक्तम् अस्तु तर्हि छात्रे गृहीतम् तर्हि एवं रीत्या समये कार्यतावच्छेदकसम्बन्धः परिष्कृतः इदानीं व्यभिचारं वारयामि पश्यन्तु व्यभिचारवारणम् अत्यन्तं सुलभम् किमुच्यते इयं पर्वतवह्निमा नित्याकारकपरामर्शिणे जायमाना या अनुमितिः सा धूमत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता विशिष्ट वन्यत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन पर्वतत्वे एव जायते द्रव्यत्वे न जायते इदं गृहीतम् आम् आम् एवं वन्यव्याप्य आलोकत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता विशिष्ट वन्यत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन अनुमितिः द्रव्यत्वे एव जायते न तु पर्वतत्वे तर्हि कार्यतावच्छेदकसम्बन्धः भिन्नः भिन्नः जातः इदानीम् इयम् अनुमितिः पर्वतत्वे जायते चेत् तत्र धूमलिङ्गकपरामर्शः वर्तते इयम् अनुमितिः द्रव्यत्वे जायते चेत् तत्र आलोकलिङ्गकपरामर्शः अस्ति इति कृत्वा न व्यभिचारः गृहीतम् परामर्शयोः भिन्नता आगता अत्र
परामर्शयोः भिन्नत्वम् आगतम् अतः वारणम्। न न न परामर्शयोस्तु भिन्नत्वं पूर्वमपि आसीत्, कार्यतावच्छेदकसम्बन्धः भिन्ना भिन्नः। पूर्वं भवता किं कृतम् आसीत्, कार्यं द्वाभ्यां परामर्शाभ्याम् एकैव अनुमितिर्जायते, एकविधैव अनुमितिर्जायते। तर्हि सा अनुमितिः धर्मिता, पूर्वं शुद्धधर्मितावच्छेदकता एव सम्बन्धः आसीत्, नाम पूर्वं तु केवलं वन्यत्वावच्छिन्नप्रकारता निरूपित विशेष्यतावच्छेदकता, अयमेव कार्यतावच्छेदकसम्बन्धः। तर्हि एतेन सम्बन्धेन अनुमितिस्तु द्रव्यत्वेऽपि जायते पर्वतत्वेऽपि जायते, वन्यत्वावच्छिन्नप्रकारतानिरूपितविशेष्यतावच्छेदकतासम्बन्धेन अनुमितिः द्रव्यत्वेऽपि जायते। आम् पर्वतत्वेऽपि जायते, पर्वतत्वेऽपि जायते, कुतः पर्वतो वन्यमान् द्रव्यं वन्यमत् इति समूहालम्बनात्मक अनुमितिः। आम् द्रव्यद्वयं भासते तत्र। आम् अतः उभयत्र जायते, किन्तु उभयत्र उभौ परामर्शौ वर्तेते वा? द्रव्यत्वे तु आलोकलिङ्गकपरामर्शः एव अस्ति धर्मितावच्छेदकतासम्बन्धेन, धूमलिङ्गकपरामर्शो नास्ति। नास्ति। पर्वतत्वे तु धूमलिङ्गकपरामर्शः एव अस्ति धर्मितावच्छेदकतासम्बन्धेन, आलोकलिङ्गकपरामर्शो नास्ति इति कृत्वा व्यभिचारः। इदानीं वन्यत्वावच्छिन्नप्रकारतानिरूपित विशिष्यतावच्छेदकता अयमेव सम्बन्धो न, किन्तु कारणतावच्छेदकसम्बन्धस्य प्रवेशः कृतः। धूमत्वावच्छिन्नप्रकारतानिरूपित विशिष्यतावच्छेदकता विशिष्ट, वन्यत्वावच्छिन्नप्रकारतानिरूपित विशिष्यतावच्छेदकता अयं सम्बन्धः। तर्हि एतेन सम्बन्धेन अनुमितिः कुत्र जायते? पर्वतत्वे, पर्वतत्वे एव जायते। आलोकत्वावच्छिन्नप्रकारतानिरूपितविशेष्यतावच्छेदकता विशिष्ट, वन्यत्वावच्छिन्नप्रकारतानिरूपितविशेष्यतावच्छेदकता सम्बन्ध, एतेन सम्बन्धेन अनुमितिः कुत्र जायते? द्रव्यत्वे, द्रव्यत्वे एव जायते। तर्हि तत्र धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वलिङ्गकपरामर्शः अस्ति, अतः न व्यभिचारः। एवं खलु? आम् सर्वे ज्ञातमिदम्? इदानीम् इदं तु नाम अयं तु दृष्टान्तः, मूले पङ्क्तिरस्ति परामर्श कारणता विचारदर्शितरीत्या व्यभिचारस्य वारणं कुर्मः इति उक्तम्, तस्य अयं विचारः मया उक्तः भवता निकटे। पश्यतु पङ्क्तिं कथमस्ति, अहं एतत् पुस्तकं न उद्घाटितवान् एतावता। इयमेव अस्ति, इयमेव पङ्क्ति अस्ति, परामर्शकारणता विचारदर्शितदेश व्यविचारस्य वारणीयत्वात्, वारणीयत्वात् इति वर्तते। तर्हि प्रकृतेपि यः व्यविचारः पूर्वं प्रदर्शितः सः व्यविचारः वारणीयः। पूर्वं कथं व्यविचारः प्रदर्शितः आसीत् भवन्तः स्मरन्ति चेत्, पश्यतु एकवारम् अहं स्मारयामि। पूर्वम् एवमुक्तमासीत्, शाब्दबोधः प्रकारतासम्बन्धेन पदार्थेऽपि उत्पद्यते, तत्र तु विशेष्यतावच्छेदकतासम्बन्धेन उपस्थितिर्नास्ति इति कृत्वा व्यभिचारः। सौरभ स्मर्यते? आम्। तर्हि तस्य अनया रीत्या वारणं कर्तव्यं, कथं क्रियते? स्वजनक कथं वक्तव्यं? स्वजनक वृत्तिज्ञानीय विशेष्यतावच्छेदकता विशिष्ट विशिष्यतावच्छेदकता सम्बन्धेन शाब्दबोधं प्रति प्रकारतासम्बन्धेन पदार्थोपस्थितिः कारणम् इति वक्तव्यम्। नाम किं कर्तव्यमस्ति? भवता उक्तं
पदार्थे प्रकारता संबंधेन शब्दबोधा जायते तत्र प्रकारता संबंधेन उपस्थितिर नास्ति। तरीहि कार्यतावच्छेदक संबंध प्रकारता संबंध भवता कृत स्वीकृतः शुद्ध प्रकारता संबंध स्वीकृतः अतः भवतां क्लेशः जायते। उपस्थितिस्तु प्रकारता संबंधेन प्रकारे भवति विशेष्य तु नैव भवति। तर्हि किं कर्तव्यं? शुद्ध प्रकारता इदानीं प्रकारता संबंध नैव स्वीकर्तव्यः। अवच्छेदकतादृश अवच्छेदकता विशिष्ट विशेषतावच्छेदकता सम्बन्धः कार्यतावच्छेदकसम्बन्धः नाम पश्यतु पुस्तकम् उद्घाटयामि। पदार्थ ही प्रकारता संबंध शब्द प्रत्यय तथा प्रकारता संबंध है पदार्थ उपस्थित है अभावात् प्रकार निष्ठ प्रत्यय सत्य पदार्थ उपस्थित है हेतुता विविचारेण कल्पयितुम् अशक्या। एवं भवेत् पश्यतु स्वं पदार्थ उपस्थिति स्वजनकं वृत्तिज्ञानम् कीदृशं वृत्तिज्ञानम्? पूर्वं द्रव्यं घट इति स्थलावसावेश चिन्तितमासीत्। तर्हि तत्र घटपदजन्य पदार्थो घटः घटपदजन्य बोधविषयो भवतु इत्याकारकं वृत्तिज्ञानम्। इत्याकारिकात् इच्छा घटः घटपदवाच्यः इत्याकारकं वृत्तिज्ञानम्। तत्र वृत्तिज्ञाने विशेषविधया भासते घटः विशेष्यता घटे विशेष्यतावच्छेदकं घटत्वम्। स्वं पदार्थोपस्थितिः घटः इत्याकारिका पदार्थोपस्थितिः स्वजनकवृत्तिज्ञानीय विशेष्यतावच्छेदकता घटत्वे तद्विशिष्टा अवच्छेदकता घटत्वे तद्विशिष्ट प्रकारता सापि घटत्वे। अत्यंतं सामान्य विषयः चिन्तां मा कुर्वन्तु। किं वक्तव्यमस्ति मया? वृत्तिज्ञानी विशेष्यतावच्छेदकता घटत्वे वर्तते। पदार्थोपस्थितौ घटा विशेष्यविधया भासते घटत्वं प्रकार विधिया भासते। तर्हि पदार्थ उपस्थिति प्रकारतापि घटत्वे एवं शाब्दबोधेपि घटः द्रव्यांशे घटः प्रकार विधिया भासते तदुपरि घटत्वं प्रकार विधिया भासते। तर्हि शाब्दबोध निरूपित प्रकारतापि घटत्वे एवं खलु? आम् सही कथं गृहीतम्? आम् गृहीतम्। शाब्दबोध निरूपित प्रकारता घटत्वे पदार्थ उपस्थिति निरूपित प्रकारता घटत्वे एवं वृत्तिज्ञानी विशेष्यतावच्छेदकता अपि घटत्वे। तर्हि वृत्तिज्ञानीय विशेष्यतावच्छेदकता विशिष्ट प्रकारता कुत्र घटत्वे? तद्विशिष्ट प्रकारता कार्यतावच्छेदक संबंध। स्वं पदार्थोपस्थितिः स्वजनक वृत्तिज्ञानीय विशेष्यतावच्छेदकता विशिष्ट प्रकारता पदार्थोपस्थिति विशिष्ट निरूपित प्रकारता तादृश प्रकारता विशिष्ट प्रकारता शब्दबोधीय प्रकारता। इदं गृहीतम्? आमाम्। वैशिष्ट्यं प्रयोज्यत्व संबंधेन घटत्वे वृत्तिज्ञानी विशिष्यतावच्छेदकता वर्तते अतः पदार्थोपस्थिति निरूपित प्रकारता घटत्वे भवति
अतः शब्दबोध निरूपित प्रकारता घटत्वे भवति। तर्हि स्वजनक वृत्तिज्ञानीय विशिष्टतावच्छेदकता विशिष्ट प्रकारता संबंधेन शब्दबोधं प्रति प्रकारता संबंधेन स्वजनक नाम स्वजनक वृत्तिज्ञानीय प्रकारता विशिष्ट प्रकारता प्रकारता संबंधेन पदार्थ उपस्थित कारण इति स्वीकरोतु। पुनर्वदामि स्वजनक वृत्तिज्ञानीय विशिष्टतावच्छेदकता विशिष्ट प्रकारता संबंधेन शब्दबोधं प्रति प्रकारता संबंधेन पदार्थ उपस्थिति कारण इदं स्वीक्रियते। शब्दानामेव प्रपञ्चः वर्तते, विषयस्तु अत्यन्तं सामान्यः अस्ति। पश्यतु एतादृश संबंधेन शब्दबोधः कुत्र उत्पद्यते, प्रकारे एव न तु विशेष्ये। घटत्वे एव अयम् एतादृश संबंधेन पदार्थ शब्दबोधः उत्पद्येत। पदार्थे नाम घटे एतादृश संबंधेन शब्दबोधः न जायते। शब्दोदा घटे जायते केन संबंधेन, विशेषता संबंधेन। प्रकारता संबंधेन जायते चेदपि तत्र सा प्रकारता विशेष्यतावच्छेदकता विशिष्टा न भवति। घटत्वे वृत्तिज्ञानीय विशेष्यतावच्छेदकता वर्तते। घटे अस्ति वा? नास्ति। नास्ति। वृत्तिज्ञानीय विशेष्यतावच्छेदकता घटत्वे न तु घटे। अतः तादृश वृत्तिज्ञानीय विशेष्यतावच्छेदकता विशिष्ट प्रकारता कुत्र भवेत्? घटत्वे एव न तु घटे। एवं खलु? अतः तादृश विशेष्यतावच्छेदकता विशिष्ट प्रकारता संबंधेन शब्दबोधं प्रति प्रकारता संबंधेन वृत्तिज्ञानं कारणम् इति कार्यकारणभाव स्वीक्रियते। एव सति पदार्थे एतादृश संबंधेन शब्दबोधोपि नास्ति, तर्हि तत्र प्रकारता संबंधेन इयम् उपस्थितिर्न भवति चेदपि क्षतिर्नास्ति। गृहीतम्? अन्तिमं यदुक्तं तत् नाम एवं गृह्णातु, एतादृश विशेषतावच्छेदकता सम्बन्ध नाम अन्तिमं नाम कथं किं न गृहीतम्? नाम प्रकारता सम्बन्धेन उपस्थितिः पदार्थे नास्ति। पदार्थे नास्ति यतोहि मया दिनद्वयात् प्राक् उक्तम् आसीत्, पदार्थोपस्थितिः कथं जायते? केवलम् एकं तु यथा घटपदेन पदार्थोपस्थितिर्जाता, तर्हि तत्र उपस्थितो किं भासेत? घटः घटत्वं तयोः सम्बन्धः, घटः इत्येव उपस्थितिः। तत्र घटः क्वचित् प्रकारविधया पदार्थ उपस्थितो न भासते। घटः विशिष्यविधया भासते, तदुपरि घटत्वं। द्रव्यम् इति पदात् उपस्थितिर्जाता चेत् द्रव्यम् इत्येव उपस्थितिः। द्रव्यं विशिष्यविधया भासते, द्रव्यत्वं प्रकारविधया भासते, द्वयोः सम्बन्धः भासते। तर्हि उपस्थितिः विशेष्यता सम्बन्धेन पदार्थे भवति, प्रकारता सम्बन्धेन पदार्थे न भवति। यदि उपस्थितौ घटः प्रकारविधया भासेत, तदा पदार्थोपस्थितिनिरूपितप्रकारता घटे भवेत्। घटः भासते वा पदार्थोपस्थितौ प्रकारविधया? न भासते। तर्हि प्रकारता सम्बन्धेन पदार्थोपस्थिति घटे न भवति। एवं खलु? तर्हि कार्यतावच्छेदकसम्बन्धः कः? तादृशधर्मितावृत्तिज्ञानी विशेष्यतावच्छेदकता विशिष्टप्रकारता विशिष्टप्रकारतासम्बन्धः, अथवा एक द्वितीयां न स्वीक्रियते चेदपि धर्मितावच्छेदकता विशिष्टप्रकारता इत्येवेति सम्बन्धः कार्यतावच्छेदकसम्बन्धः। तर्हि एतेन सम्बन्धेन पदार्थोपस्थितिः कुत्र भवेत्? घटत्वे एव। क्षन्तव्य, एतादृशसम्बन्धेन शब्दबोधः कुत्र उत्पद्यते? घटत्वे एव, न तु घटे।
पूर्वं भवता आक्षेपः कृतः आसीत् शाब्द पदार्थेपि शाब्दबोधः उत्पद्यते प्रकारता संबंधेन द्रव्यं घटः इत्याकारक शाब्दबोधः प्रकारता संबंधेन घटेपि उत्पद्यते द्रव्यनिष्ठ विशेषता निरूपित प्रकारता घटे भास घटे भवति तत्र शाब्दबोधः प्रकारता संबंधेन भवति तत्र तु पदार्थ उपस्थिति प्रकारता संबंधेन नास्ति अतः व्यभिचारः इदानीं किम् उच्यते पदार्थ उपस्थितेः शाब्दबोधस्य च विषयनिष्ठ प्रत्यासत्या कार्यकारणभावः तर्हि कार्यतावच्छेदकता कार्यतावच्छेदक सम्बन्धः केवलं प्रकारता सम्बन्धो न किन्तु वृत्तिज्ञानी विशेषतावच्छेदकता विशिष्ट प्रकारता कार्यतावच्छेदक सम्बन्ध तर्हि एतादृश विशेषतावच्छेदकता विशिष्ट प्रकारता कुत्र भवति घटत्वे एव न तु घटे तर्हि एतादृशसम्बन्धेन शाब्दबोधः कुत्र उत्पद्यते घटत्वे एव न तु घटे तर्हि घटे एतादृशसम्बन्धेन शाब्दबोधोऽपि नोत्पद्यते तर्हि तत्र प्रकारतासम्बन्धेन पदार्थ उपस्थितिरपि नास्ति तर्हि क्षतिर्नास्ति गृहीतम् एवञ्च परामर्श कारणता दर्शित किं कथं पंक्ति अस्ति परामर्श विचार दर्शित दिशा परामर्श विचार दर्शित दिशा व्यभिचारस्य वारणीयत्वात् इति इत्ययं पक्षः अत्र समाप्तः उत्तरगतम् वाणीयत्वादिति चेत् तर्हि तद्धर्मावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता सम्बन्धेन शाब्दबोधं प्रति तद्धर्मभेदस्यापि हेतुतायाः स्वीकरणीयत्वात् न घटो घटः इत्यादि स्थले शाब्दबोधापत्तिः श्वः वदामि इदम् अत्र शनैः उच्यते विषयः शनैः समाप्यते क्लेशो नास्ति खलु धर्मस्य